हरे श्रीनिवास। मूकपञ्चशति मन्दस्मितशतकम्। अश्रान्तं परतन्त्रितः पशुपतेस्त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैर्वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवच सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलतिप्रियस्य वदना लोके समाभाषणे शक्ष्णे कुट्मलतिप्ररूढपुलके चाश्लेषणे पुल्लति। किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं स्विन्नैकटिकं गिरो मधुरिमाभ्यासाय नव्यं पया श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवीविभ्रमसन्ततेः पशुपते स्वाध्वीदृशां पारणा। जीवातुर्मदनश्रियः देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। सूतिश्वेतिमकन्दलस्य वसति शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः। वाटिकाचन कौसुमी मधुरिमा स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभाचातुरी। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरायिव करा हंसाङ्कुरास्ते हठा दालोकेन निहन्युरन्धतमस स्तोमस्य मे सन्ततिम्। उत्तुङ्गस्तनमण्डलस्य विलसल् लावण्यलीलानटी रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी। श्रीकामाक्षि तव स्मितत्यदुदिततिर्बिम्बोष्ठकान्त्यङ्कुरैश्चित्राविद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम्। स्वाभाव्यात्तव वक्त्रमेव ललितं सन्तोषसम्पादकं शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम्। अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकं कामाक्षि स्फुरिते शरद्विलसिते कीदृग्विधं भाजते। पुंभिर्नर्मलमानसैर्विदधते मैत्रीरसं निर्मलं कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतराम्। सूक्तिं प्रक्ष्मळयन्ति निर्मलगुणां यत्तावका सेवका स्तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भय निन्दुं किञ्च विमोहयन् पशुपतिन् विश्वार्तिमुच्चाटयन्। हिंसन् संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयतापतमसो विद्वेषणे चेष्टताम्। क्षेपीयः क्षपयन्तु कल्मषभयान् यस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः। पीडाकर्मठकर्मघर्मसमया व्यापारतापानला श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनी श्रीकराः। श्रीकामाक्षि तव स्मितैन्दवमहा पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम्। दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यमाबिभ्रते किङ्किङ्कैरवसाहचर्य पदवीरीतिं न धत्ते पदम्। मन्दारादिषु मन्मथारिमहिषी प्राकाश्यरीतिं निजां कादाचित् कतया विशङ्क्य बहुशो वैषद्यमुद्रागुणः। श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुका सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम्। इन्धाने भवभीतिहोत्रनिवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलम्। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। भाषाया रसनाग्रकेलनजुष शृङ्गारमुद्रा सखी लीलाजातिरते सुखेन नियम स्नानाय मेनात्मजे। श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभाचातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मिता मरधुनी कल्लोल जालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुल्लोलेषु येषु चेतः क्षीरपयोधिमन्थनचलत् रागाख्यमन्धाचला क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधाम्। स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत्यानन्द वीचीमयी। आलोके तव पञ्चसायकरिपो वृद्धामकौतूहला प्रेङ्खन्मारुतघट्टनप्रचलिता दानन्ददुग्धाम्बुधेः। काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरास्मितमिति व्याकुर्वते सर्वदा। सूक्तिशीलयते किमद्रितनये मन्दस्मितात्ते मुहुर्माधुर्यागमसम्प्रदायमथवा सूक्तेस्तु मन्दस्मितम्। इत्थं कामपि गाहते मम मन सन्देहमार्गभ्रमीं श्रीकामाक्षि स्नपारमार्थ्यसरणि स्फूर्तौ निधत्ते पदम्। क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि श्रेणीवाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे। निर्वाणाङ्कुरसार्वभौमपदवी सिंहासने आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविम्। कामाक्ष्या मृदुलस्मितांशुलहरी ज्योत्स्नावयस्यान्विता आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम्। इति श्रीकामाक्षी चरणविन्दमिलिन्देन मूककविना विरचितायां नवरसालङ्कारव्यङ्गसङ्गतायां मूकपञ्चशत्यां मन्दस्मितशतकम्।